ओम श्री गुरुभ्यो नमः। हरि ओम। दुषस्वानः समिधामग्ने अद्यशोचा बृहद्या जतं धूमवृण्वन् उपस्पृश दिव्यं सानस्तूपैः संरश्मिभिस्ततनः सूर्यस्य राशंसस्य महिमानामेषामुपस्तोषामय जतस्या यज्ञैः ये सुकृता वशुचायोधियन्दा स्वदन्ति देवा उभयानि हव्या ईलेन्यं वो असुरं सुदक्षामन्तरदूतं रोदासी सत्यवाचं मनुष्यदग्निं मनोनासमिद्धं समद्दराय सदमिन्मा हेम सपर्यवो भरामाना अभिज्ञप्रविञ्जते नमसा बर्हिरग्नौ आजुह्वानाघतपृष्ठं पृषद्वदध्वर्यवो हविषामर्जयध्वं स्वाद्यो विदुरो देवयन्तो शुश्रयुरतयुर्देवताता पूर्वेषु शन्नमातरा आर्हाने समग्रवो न समानेष्वञ्जन् उतयोशाने दिव्ये महीना उषासानक्ता आसुदिगे एव धेनुः बर्हिषदा पुरुहूते मगोनि आयज्ञे सविताय श्रयेतां विप्रा यज्ञेषु मानुषेषु कारो मन्ये वाञ्जातवेदसाय जद्धि ऊर्धन्नो अद्धरं कृतं हवेषु ता देवेषु वनतो वार्याणि आभाराति भाराति बसजोषा इला देवैर्मानुष्येभिरग्निः सरस्वती सारस्वतेभिरर्वाक्तिस्रो देवीर्बर्हिरेदं सादन्तु तन्नस्तुरेपमदा पोषयित्नुदेवत्वष्टिर्विराराणस्य स्व यतो अवीरः कर्मण्यस्य दक्षो युक्तग्रावाजायाते देवकामः वनस्पते वासजोपादेवानग्निर्हविष्यामितासु उदयाति सेदुहोता सत्यतारो यजाति यता देवानाञ्जनेमा निवेदा आयाख्यज्ञे समिधानो अर्वाङ्गिन्द्रेण देवैः सरतन्तुरेभिः बर्हिर्न आस्तामदेतस्य पुत्रा स्वाहा आदेवा अमृतामादयन्ताम् अग्निं वो देवमग्निभिः सजोषाय जिष्टं दूतमद्धरे कृणध्वं यो मर्ते एषु निद्रो विररता वातपुरमूर्धा गतान्नः पावकः प्रोतदश्वो नयवासे विश्यन्निदामः संवराणाद्वस्तात् आतस्य वातो अनोवाति शोचिरतस्मते वजानं कृष्णमस्ति उद्यस्यातेन वाजातस्य विष्णोऽग्ने चरन्ति जरा आयुधानाः अच्छाद्यामारुषो धूमये एति सन्धूतो अग्ने ईयासे हि देवान् वियस्याते पृथिव्यां पाजो अश्रयत् शयदन्ना आसमव्यक्तजम्भैः सेने एव सृष्टाप्यसीतिष्ठयति यवन्नदस्म जुह्वा विवेक्षि तमिद्दोषातामुषस्य विष्टमग्निमत्यन्नमर्जयन्तनराः निशिशाना अतिथिमस्य यो नो उदीदाया शोचिराहूतस्य वृष्णाः सुसन्दृक्ते स्वनीकप्रतीकं वियद्रुक्मो न रोचास उपाके ते स्वनीकप्रतीकं वियद्रुक्मो न रोचास सुसन्दृक्ते स्वनीकप्रतीकं वियद्रुक्मो न रोचास सुसन्दृक्ते स्वनीकप्रतीकं सुसन्दृक्ते स्वनीकप्रतीकं वियद्रुक्मो न रोचास उपाके दिवो न ते तन्नतुरे शुष्मश्चित्तो न सूरः पतिचक्षिभानुं यथा आपस्वाहाग्नये दाशेमपरीलाभिर्घृतवद्भिश्च हव्यैः तेभिर्नो अग्ने अमितैर्महोभिशतं पूर्भिरायासीभिर्निपाहि या वा ते सन्ति दाशुषे अदृष्टा गिरो वायाभिर्नृवतीरुष्याः ताभिर्नस्सो नो सहसो निपाहि स्मत्सूरीञ्जारतृञ्जातवेदः निर्यत्पूते वस्वधीतुषु जर्गात् स्वया कृपा तन्वा आरोचामानः आयो मात्रो ऋषेन्नो जनिष्ठदेव यज्ञाय सुक्रतुः पावकः एतानो अग्ने सौभागादिदीह्य विकृतं सुचेता संवतेम विश्वास्तोतृभ्यो गणते च सन्तु यूयं पात स्वस्तिभिः सदा नः प्राग्नये तपसे भरद्भं प्रभशुक्राय भानवे भरद्दं हव्यं मतिं चाग्नये सुपूतं यो दैव्यानि मानुषाजनों शन्तर्विश्वानि यो दैव्यानि मानुषाजनों शन्तर्विश्वानि विद्मना जिगाति सगत्सो अग्निस्तरुणश्चिदस्तु यतो यविष्टो अजानिष्टमातुः संयोवना इवते शुचिदन्भूरि चिदन्नासमिदत्ति सद्यः अस्य देवस्य संसद्यनि केयं मर्ता सश्येतञ्जागृभ्रे नियोगृभं पौरुषेयमुवोचा दुरोकामग्निरायवे शुशोच अयं कविरका विशुप्पचे तामर्तेष्वग्निरमृतो निधायि तमानो अत्र झोरस्सहस्वस्सदात्रे सुमना सस्याम तमानो अत्र झोरस्सहस्व तमानो अत्र आयो यो देवकृतं
अयं कविरकाविशप्पचे एतामृतेष्वग्निरमृतो निधायि समानो अत्र जोहरस्सह स्वस्सदात्रे सुमना सस्याम आयो यो निन्देवकृतं ससादक्रत्वा ह्या अग्निर्मृताङ्गतारीत तमोषाधीश्च वृणश्च गर्भं भूमिश्च विश्वदाय संबिभर्ति ईशे ह्या अग्निर्मृतस्य भूरेरीशे रायस्वीर्यस्य धातोः मात्वा वयं साहसावन्नवीरामाप्सावः परिषदा ममादुवः परिषद्यं हिरानस्य रेक्नो नित्यस्य रायुः पतायस्याम न शेषो अग्ने अन्नजातमस्तचेतानस्य मापतो विदुक्षः न हि गर्भायारानसुषेवोऽन्योदर्यो मना सामन्तवाओ अधा आचिदोकः पुनरित्स एत्यानो वाज्याभीशाले एतनव्याः तमग्ने वनुष्यतो निपाहितमो न सहसावन्नवद्यात् सन्त्वाध्वस्मन्वदभ्ये एतपातः सम्रयस्पृहयाय सहस्रे एतानो अग्ने सौभागादिदीह्य पिकृतं सुचेता संवतेम विश्वास्तोत्रभ्यो अगणते च सन्तु यूयं पात स्वस्तिभिः सदा नः प्राग्ने तपसे भरद्भङ्गिरन्दिवो आरतये पृथिव्याः यो विश्वेशाममितानामुपस्थे वैश्वानरो वा आवृधे जा अग्रवद्भिः पृष्ट येषाममितानामुपस्थे वैश्वानरो वा आवृधे जा अग्रवद्भिः पृष्टो दिविदा यज्ञः पृथिव्यान्नेता सिन्धूनां वृषभस्त्यानां समानो शीरभिविशो विभाति वैश्वानरो वा आवधानो वरेण समानो शीरभिविशो विभाति वैश्वानरो वा आवधानो वरेण तद्भ्याविशा आयन्नसिक्नेरसमना जहातिर्भोजानानि वैश्वानरपूरवेशोषुचानः पुरो यदग्ने तरयन्नदीदेः तवत् धातु पृथिवी उत द्योर्वैश्वानरव्रतमग्ने सिचन्त तं भासा रोदासि आता तञ्छाजस्येन शोचषा शोषुचानः त्वामग्ने हरितो भावशाना गिरस्सचन्ते अधुना यो घृताचीः पतिं कृष्टीनां रथ्यं रयीनां वैश्वानरमुषसाङ्केतुमह्नां ते आसुर्या अम्बसावो निरन्वन्कतुं हिते मित्रमहो जुषन्ता तन्दस्योङ्ग्रोकासो अग्न आज उरुज्योतिर्जनयन्नार्याय सजायामानः परमे व्योमन्वायुर्नपाचः परिपास सद्यः त्वं भुवाना जनयन्नभिक्रन्नपत्याय जातवेदो दशस्यन् तामग्ने अस्मे इषमेराय स्ववैश्वानरद्युमतीं चातवेदः ययाराधः पिन्वास विश्ववारपृथिशवो दाशुषे मर्त्याय तन्नो अग्ने मघवद्भिः पुरुक्षं रयिन्वाजं शुत्यैवस्व वैश्वानरमहेनः शर्मा इच्छरुद्रेभिरग्ने वसुभिः सजोषाः प्रसम्राजो असुरस्य प्रशस्तिं पुंसहृष्टिनामानुमाद्यस्य इन्द्रस्य बप्यतवसस्कृतानि वन्दे दारुं वन्दामानो विवक्मि कविं केतुं धासिं भानुमद्रेर्हिन्वन्ति सम्राज्यं रोदस्योः पुरन्दरस्य गीर्भिराविवासे अग्नेर्वतानि पूर्व्या महानि यकृतोन्गथिनो अमृतवाचः पणीङ्ग्रश्रद्धाङ्गावधाङ्गायज्ञान् प्रपतान्दस्योङ्ग्रग्निर्विवाय पूर्वश्चकारापाराङ्गयज्योन् यो आपाचीनेतमासमदन्तेः प्राचीश्चकारणतामश्चेभिः तमेषानं वस्वो अग्निङ्ग्रे निशेनानतन्तमयन्तं पृतन्योन् यो देह्यो नमः यो देह्यो अनामयद्वधस्नेर्यो अर्रपत्नेर्षश्चकार स निरुद्ध्यानहोषो यह्वो अग्निर्विशश्चक्रे बलिहृतस्सहोभिः यस्य शर्मन्नुपविश्य जना आसये वैस्तस्तु सोमतिं भिक्षामानाः वैश्वानरो वरमारोदस्यो राज्ञः सादपित्तोरुपस्थम् आदेवो दादे बुध्न्या आवसूनि वैश्वानर उदिता आदेवो दाते बुध्न्या आवसूनि वैश्वानर उदिता सूर्यस्य आसामुद्रादवा राधा परस्मादाग्निर्दादे दिव आप्रथिव्याः वो देवञ्चित्सहसानमग्निमश्वन्नवाजनं हिषेनमो अभिः भवानो दूतो अद्धरस्य विद्वान्पना आदेवेषु विविधे तना आदेवेषु विविधे मितद्रोहो आयाह्यग्ने पथ्या अनुसामन्द्रो देवानां सख्यञ्जूषानः आसानुशुष्मैर्नदयन् पृथिव्याजम्भेभिर्विश्वामुषदग्वनानि प्राचीनो यज्ञसुदीतं हे बर्हिः प्रीणीते अग्निरीणितो न होता आमातरा विश्ववा रेहुवानो यतो यविष्टजग्निषे सुषेवाः सद्यो अध्वरेराचिरञ्जानन्तमानुषा स्वविचेतसो य एषां विषामाधाय विष्पतिर्दुरोणे अग्निर्मन्द्रो मधुवचारिता वा असा आदिवितो वह्ने राजगन्वानग्निर्ब्रह्मा निषदाने विधर्ता ज्यौश्चयं पृथिवी वा आवदाते आयं होताय जात विश्ववारं
एते द्युम्नेभिर्विश्वमातिरन्तमन्त्रयेवारन्नर्या अतक्षन् प्रियविशस्तिरन्तश्रोषामाना आये मे अस्य दीदाय नृतस्य नो त्वामग्न इमहे वसिष्ठा ईशानं सूनो सह सोवसूनां शं स्तोत्रभ्यो मघवद्भ्य आनट्यूयं पात स्वस्तिभिः सदा नः इन्धे राजासमर्यो नमो भर्यस्य प्रति एकमाहुतं घृतेन नरो हव्येभिरीलते सभाद आग्निरग्र उषसा आमशोचि अयमुष्यसुमाहाङ्गवेदिहोता आमन्द्रो मनोषो यक्वो अग्निः विभा आकस्य स जानः प्रच्छव्यां कृष्णपा विरोषाधिभिर्ववक्षे कया आनो अग्ने विवासस्य वक्तिं कामस्वदामेन पश्यस्य मा आनः कदा भावेम पतायस्य दत्तरायो वन्तारो दुष्टरस्य सादोः प्रप्रायमग्निर्भारतस्य शन्वे वियत्सूर्यो न रोचते बृहद्भाः अभियः पूर्वं पितानासतस्तोद्योतानो दैव्यो अतीतशुशोच असन्नित्वे आहवानानि भूरिभुवो विश्वे विश्वमना अनेकैः स्तुतश्चिदग्नेशन्विषयज्ञानः स्वयं वर्धस्वतन्वं सुजाता इदं वचः शतसहस्रमुदग्नये जनिश्रेष्ठद्विपर्हाः संयत्स्तोत्रभ्यः आपय भवातिद्युमदामि वचातानं रक्षोः नोत्तामग्न इमहे वसिष्ठा ईशानं सूनो सह सोवसूनां शं स्तोत्रभ्यो मघवद्भ्य आनट्यूयं पात स्वस्तिभिः सदा नः अबो ओदजार उषसा आमिपस्ताद्धोता आमन्द्रः कवितामः पावकः तदा आदिकेतुमुभयस्य जन्तोर्हव्या देवेश द्रवीणं सुकुत्सो ससुक्रतुर्यो विदुरः पनीनां पूनानो अर्कं पूर्वोजासन्नः होता आमन्द्रो विशान्दमो नास्तिरस्तमो ददशे राम्यानाम् अमोरः कविरदीदर्विवस्वान् सुसंसन्मित्रो अतीच शिवो नाः चित्रभानुरसा अम्भात्यग्रेपाङ्गर्भः प्रस्वा आविवेश ईलेन्यो वो मनोषो युगेषु समनगा आशुजग्जातवेदाः सुसन्दृशा भानुनायो विभाति प्रतिगावः समिदानं बोधन्त अग्ने याहि दूत्या मारीशन्यो देवाङ्गच्चा ब्रह्मकिता आगनेन सरस्वती मरुतो अश्विनापो यक्षि देवान् रत्यदेया आय विश्वान् तामग्ने समिधानोपशिष्टो जरूतं हन्यक्षीराय पुरन्धिं पुरणीता जात वेदो जरस्व यूयं पात स्वस्तिभिः सदा नः उशो न जारुः पुतपाजो अश्रेदविद्दद्येद्यच्छोषुचानः वृषाहरिषुचिराभा आदिभासाद्यो हिन्वान उषतीराजीगः स्वा अर्णवस्तो ऋषसामरोचि यज्ञन्तन्वान उषुजो नमन्मा अग्निर्जन्मा आनि देव आविविद्दान्द्रवद्दूतो देवयावावनिष्ठः अच्छागिरो मतयो देवयन्ति रग्नीयन्ति द्रवीणं भिक्षामानाः सुसन्दृशं सुप्पति एकं स्वञ्चं हव्यवाहामरतिं मानोषानाम् इन्द्रन्नो अग्नेवसोभिस्सजोषा रुद्रं रुद्रेभिरावाह बृहन्तम् आदित्येभिरतीतं विश्वजन्यां बृहस्पतिं ऋक्वाभिरविश्ववारं मन्द्रं होता आरमुषुजोयविष्टमग्निं विशा ईलते अद्धरेषु सहीक्षपा आवाङ्गभावद्रयीनामतन्द्रो दूतो यजथा आय देवान् महाङ्गस्य धरस्य प्रकेतो नरते तदमिता आमादयन्ते आविश्वे बिस्सरतै याहि देवैर्न्यज्ञे होता प्रथमस्सा देह तामीलते अजरन्दूत्या आय हविष्मन्तः सदमिन्मानोषासः यस्या देवैरासादो बर्हिरग्नेहान्यस्मै सुदिना भवन्ति दृश्चिदक्तोः पचिकितर्वसो नित्वे अन्तरदाशु शैमर्त्याय मनुष्वदग्न इह यक्षि देवान् भवानो दूतो आभिषस्तिपावा अग्निरीश बृहतो अद्वरस्याग्निर्विश्वसः विषकृतस्य कतुं ह्यस्य वसावो जुषन्ताता आदेवादादिरे हव्यवाहम् आग्ने वहः विरद्या आय देवानिन्द्रज्येष्ठः स इहमा आदयन्तां मयि यज्ञं दिवि देवेषु देहि यूयं पात स्वस्तिभिः सदा नः अगन्म महानमासाय विष्ठयो दीदाय समिद्धस्वेदूरोणे चित्रभानुम्रोदासि अन्तरुर्वे स्वा आहुतं विशतः प्रत्यञ्चं समह्ना विश्वा आदुरितानि साह्वानक्निष्टा वेदम आजातवेदाः स नो रक्षिषद्दुरितादा वद्यादस्मान् गृणत उत नो अमघोनाः तं वरो न उत मित्रो अग्ने त्वां वर्धन्ति मतिभिर्वसिष्ठाः त्वेवसु सुषननानि सन्तु यूयं पात स्वस्तिभिः सदा नः प्राग्ने विश्वशुचे धियन्धे सुरग्ने मन्माधीतिं भारध्वं भरे हवर्न बर्हिषि प्रियनानो वैश्वानराय यताय मतीनां वैश्वानराय ताम प्राग्ने विश्वशुचे धियन्धे सुरग्ने मन्माधीतिं भारध्वं भरे हवर्न बर्हिषि प्रियनानो वैश्वानराय यताय मतीनां सदा
तमग्ने शोचशा शोषोचान आरोदासि अपृणाजायामानः तन्देवाङ्गभिशस्तेरपञ्चो वैश्वानरदातवेदो महिता जातो यदग्ने भुवानाव्यक्कः पशो न गोपायर्यः परिज्मा वैश्वानरब्रह्माणे विन्दगातुं यूयं पात स्वस्तिभिः सदा नः समिधा जातवेदसे देवाया देवहूतिभिः हविर्भिः शुक्रशोचषे नमस्सिनो वयन्दाशयमाग्नये वयन्ते अग्ने समिधा विदेम वयन्दाशयम सुष्टितीया चित्रा वयं घृतेनाधरस्य होतर्वयन्दे एव हविषा भद्रशोचे आनो देवेभिरपा देवहूतिमग्ने याहि वषट्कृतिञ्जुषानः तुभ्यं देवा यदाशा तस्याम यूयं पात स्वस्तिभिः सदा नः उपसद्या आयमीळुषा आसे जुहोता हविः यो नो नेदिष्टमाप्यं यः पञ्चाचर्षणीरभिनेशसा ददमे दमे कविर्गृहपातिर्युवा स नो वेदो अमात्यामग्निरक्षत विश्यताः उतास्मान् पातुं सः न वन्नस्तोमामग्नये दिवश्येनायाजीजनं वस्वः कुविद्वनातीनः स्पार्हायस्य श्रियो दृशेरैर्वीरवातो यथा अग्रे यज्ञस्य शोचातः सेमां वेद वषट्कृतमग्निर्जोषत नो गिराः यजिष्ठो हव्यवाहानः नित्तानक्षविष्पते द्विमन्तं देवधीमहे सुवीरामग्न आहुता क्षपा स्रश्चादीदिः स्वग्नयस्त्वया आवयं सुवीरस्तमस्मयोः उपत्तासातयेन रो विप्रासोऽन्ति धीतिभिः उपाक्षारासहसिनी अग्निरक्षां सिसेदति शुक्रशो चिरमर्तः शुचिः पावकयीड्याः स नो राधां सा भरेशान् सह सोयोः भगश्च दातु वार्यं तमग्ने वीरवद्यशो देवश्च सविता भगाः दितिश्च दाति वार्यम् अग्ने रक्षा आनो अम्हा सप्तश्मदेवरीशातः तपिष्टैरजरोधः अधा आमहीन आयस्य न आदुष्टो नृपीतये पूर्भावाशतपूजिः त्वन्नः पाह्यं हासो दोषावस्तरगायतः दिवानक्तामदाभ्या एनावो अग्निर्नमासोर्जोनपा आत्माहुवे प्रियञ्चेतिष्ठमरितिं सद्धरं विश्वस्य दूतममृतं स यो ओजते अरुषा विश्वभो ओजथा सतुद्रवत्स्वा आहुतः सुब्रह्मा यज्ञस्य शमेव सूनान् देवं रादो जनानाम् उदस्य शोचिरस्तादाजुह्वानस्य मेलुषाः उद्दूमासो अरुषासो दिवस्पृशस्समग्निमिन्धते नराः तन्त्वा आदूतं कृण्महे अशस्तामन् देवाङ्गावीतये एवः विश्वासो नो सह सोमर्तभोजानारास्तद्यत्वेमाहे तमग्ने घ्रपातिस्त्वं होता नो अद्धर त्वं पोता आविश्यवारप्यचे एतायक्षिवेशि च वार्यं किधिरत्नयजामानाय सुकृतो त्वं हिरत्तधासि आनारिते शीशीः विश्वामित्युजं सुशंसोश्च दक्षाते ते अग्ने स्वाहुतप्रियासः सन्तु सूरयाः यन्तारो ये मघवानो जनानामूर्वान्दयन्तगोनां येषामिला आगतहस्तादुरो न आङ्गपि प्राता निषीदाति ताङ्स्त्रायस्य सहस्रद्रोहो निदो यच्छा आनशर्मा दीर्घश्रुत समन्द्रया आच जिह्वया वह्ने रासा विदुष्टारः अग्ने रयं मघवद्भ्यो न आपाह हव्यदातिञ्च सूदया ये राधां सददत्यश्व्या आमगाकामे न शवासो महः ताङ् अम्मा सप्यप्रहे पर्तभिष्टं शतं पूर्भिर्याविष्ट्या देवो वोद्दविनोदाः पूर्णां वेवष्ट्यासुचम् उद्वा आसिञ्चद्वमुपावापनद्वमादिद्वो देव ओहते तं होता आरमद्धरस्य प्रचेद संवह्निन् देवा आकृण्वत दधा आतिरत्नं विधते स्वीर्यामग्निर्जना आयदाशुषे अग्ने भवासु शमिधा समिद्ध उत बर्हिर्व्याविस्त्रीणीतां तद्वारा उशितेर्विश्रायन्तामुत देवां ऊषत आवाहेह अग्ने एभिः हविषायक्षी देवान् स्वद्धराकृणिः जातवेदः स्वद्धराकारति जातवेदायक्षद्देवान् अमृतान् पिप्रयच्छ पं सविश्वार्यान् प्रचेतः सत्याभावन्त्वाशिषो नो अद्य तामते दादिरे हव्यवाहन् देवासो अग्न ऊर्जानुपातम् ते ते देवा यदाशा तस्याम महो नो रत्नाविदाध इयानः ते हयत्पितरश्चन्न इन्द्रविश्वा आवामा जारितारो असन्वन् ते गावस्सुदिगास्त्वेह्यश्वास्त्वं वसुदेव यते वनिष्ठः राजे एव हि जनिभिक्षे शेवावद्युभिरभिविदुष्कविः सन् पिशागिरो मघवन् गोभिरश्वैस्त्वायतशीशिः राये अस्मान् इमा उत्तापस्पधानासो अत्रा मन्द्रागिरो देवयन्तीर्पस्तुः अर्वाचीते पथ्या आराये तुस्यामा ते सुमता विन्दशर्मन् धेनुन्नत्वा आसूयवासे दुदुक्षन्नुपब्रह्मान् ससुजे वसिष्ठः तामिन्मे गोपातिं विश्वा आहान इन्द्रसुमतिं गन्त्वच्छा अर्णां सुचित्पपछाना सुदास इन्द्रो गाधान्याकृणोत्स पारा शर्धन्तं शिम्यमुचतस्य नव्यशापं सिन्धो नाम कृणोदशस्तेः पुरोलायतुर्वशोक्षुरासीद्राये मत्स्या आसो निशीता अपि एव शुष्टिं चक्रुर्भगावो दृह्युवशसकासका आयमतरद्विषोचोः
आपक्तासो अबलानसो अबनन्तालेनासो विशानिन शिवासाः आयोना यत्सधमा आरस्य गव्यातत्सभ्यो अजगन्युधानरन पुराध्यो ओ अदितिं श्रेवयन्तो चेतसो विजागृभ्रे प्रश्ने बह्ना विव्यक्पतिवें पत्यामानः पशुष्कविराशयच्चायामानः ईयुरर्थन्नन्यर्थं प्रश्ने माशुश्च नेदापित्तं जागाम सुदास इन्द्रस्तुतका अङ्गमित्तानरन्धयन्मानो शैवद्रीवाचः ईयुर्गावो नयवा साधगो अपायथा कृतमभिमित्रं चितासाः प्रश्ने गावः प्रश्ने निप्रेषितास शुष्टिञ्चक्रनुयुतोरन्तायश्च एकञ्च विंशतिञ्च शवस्या वै कर्णयोर्जनान् राजान्स्ताः तस्मो न सद्मन्निशेषादिबर्हिः शूरस्सर्गामकृणोदिन्द्रा येषाम् अधश्रुतं कवशं वृद्धमप्सु निद्रह्यं निव्रणग्वज्राबाहोः विनाना अत्रा सख्याया सख्यं त्वायन्तो ये अमादन्ननुत्वा सद्यो विश्वा आद्रह्मितान्येषामिन्द्रः पुरस्सः सा सप्तदर्दः व्यानावस्यतित्सा वेगं भाग्येष्मापुरं विदते मृदवाचं निगव्यवो नावो द्रह्युवश्च षष्टिशतासु शुपषट्सहस्रा षष्टिर्वीरासो दिषड्दो वोय विश्वेदन्दस्य वीर्या आकितानि इन्द्रेणैते तत्सा वो वेवेशाना आपो न सृष्टा आदवन्तनीचीः दुर्मित्रासः प्रकलविन्मिमाना जहुर्विश्वा निभोजाना सुदासे अर्धं वीरस्या शतपामानिन्द्रं पराशर्धं तन्नुनिदे अभिक्षाम् इन्द्रो मन्यं मन्यम्यो मिमाय बेजपथो वर्तनिं पत्यामानः आध्रेण चित्तद्वेकं चकारसिंह्यं चित्पेत्वेनाजगान अवशक्तिर्वेश्या आविश्चिदिन्द्रः प्रायच्छद्विश्वा भोजाना सुदासे शश्वन्तो हि शत्रावोरार्दुष्टे भेदस्या चिच्छ शश्वन्तो हि शत्रावोरार्दुष्टे भेदस्या शश्वन्तो हि शत्रावोरारधुष्टे भेदस्या चिच्चर्दातो विन्दरन्धिं अर्ताङ्गेन स्तुवतो यः क्नोति तिग्मं तस्मिन् विजाहि वज्रामिन्द्रा आवदिन्द्रै यमुना तित्सावश्च प्रात्रा भेदं सर्वता तामशायत अजासश्च शीघ्रावोक्षावश्च बलिं शीर्षाणे जभ्ररश्व्याने नता इन्द्रसुमतयो नराय सञ्चक्षे पूर्वा उषसो ननोत्नाः देवा कञ्चिन्मान्यमानञ्जागन्तावत्मना बृहतः शम्भारम्भेत् पर्यगृहादमामतस्त्वाया पाराशरशतया आतुर्वसिष्ठः नते भोजस्या सख्यं रशन्तादा आसूरिभ्यस्विदिनाव्युच्चान् तेनप्तुरदेववातश्च ते गोर्दारता वधूमन्ता सुदासाः अर्हन्नग्ने पैजवनस्य दानं होते एव सत्मपर्ये मिरेभन् चत्वारो मा पैजवनस्य दानास्मिद्दिष्टैः कृशनिनो अनिरेक ऋज्रासो मापि च विष्टा सुतासस्तोकन्तोका यशवासे वहन्ति यस्य शवोरोदासि अन्तर्वे शीर्ष्णे बबाजा अविभक्ता सप्तेदन्दन्न शवतो अग्नन्तिन युद्धामदिमाशिषादभीके मन्नारोमरतस्यश्चतानु दिवो ओदासन्न पितरं सुदासाः अविष्टना पैजवनस्य केतुं धूनाशं क्षत्रमजरन्दुवोयो यस्तिग्मशिङ्गो वृषभो न भीम एकः कृष्टेश्चावयाति प्रविश्वाः यश्श्वातो अदा आशुषो गयस्य प्रयन्तासु शुश्वेतराय वेदाः तं हत्यदिन्द्रकुत्सामावशुश्रूषमानस्तन्वा आसमर्य दासंयच्छुष्णङ्कुयावन्यस्मा अरन्दया आर्जुनेया शिक्षन् तन्द्रष्णोदिशदा वेदहो व्यम्प्रावो विश्वाभिरोतिभिः सुदासं प्रपौरो कुत्सिन्द्रसदस्य मा वहा क्षेत्रा साता वित्तहत्ये एषुपूरं तण्डभिर्नमनो देववीतो भूरि येन वित्राहर्यश्वहंसि तवच्चोत्नानि तन्निदस्युञ्जमोरिन्तुनिञ्चा स्वा आपयदभीताय सहन्तो तवच्चोत्नानि वज्रहस्तानि न वयत्पुरो अनवतिञ्चा सद्यः निवेशाने शततमाविवेशीरहञ्च वृत्तिन्नमोचमुताहन्न सनाताता इन्द्रभोजानानि रातहो व्यायदाशुषे सदासे कृष्णे ते हरिविशानाय नज्मिव्यन्तु ब्रह्माणि पुरुषा कवाजं माते अस्यां साहसावन्पृष्टावगाया भूमहरिवः परादे त्रायस्य नो विकेभिर्वरूतैस्तव प्रियासस्सूरुषस्याम प्रियास इत्ते मघवन्नभिष्टो नरो मदेम शरणे सखा आयः इतुर्वशन्यादं शिशेख्यति दिग्वाशं सङ्कर्षन् सद्यश्चिन्नुते मघवन्नभिष्टो नरशं सन्तुक्तुशासा उक्था ये ते हवेभिर्वपणीङ्कृदाशन्नस्मान् व्रणेष्वयुज्या आयतस्मै एते स्तोमा नरान् रतमतुभ्यामस्मत्यञ्चो ददातो मगानि तेषामिन्दवित्तहत्ये शिवो भूस्तका आचशूरो अविताचाननां नो इन्दशोरस्तवामानमूते ब्रह्माज्योतस्तन्वा आवावधस्व उपानो वाजान्मिमेह्युपस्तेन्यूयं पात स्वस्तिभिः सदा नः उग्रो जग्ने वीर्याय स्वदावान् हरिः ओम्।